नमो भगवते वासुदेवाय। श्रीमद्भगवद्गीता अथ गीतार तृतीय अध्याय कर्मयोग नामकम्। अर्जुन उवाच ओम जयसि चेत् कर्मणस्ते मता बुद्धिर्जनार्दन तत्किं कर्मणि घोरे मां नियोजयसि केशव। ओम विमिश्रणेव वाक्येन बुद्धिं महाशिव मे तदेकं वद निश्चित्य येन श्रेयः प्राप्नुयाम्। श्रीभगवानुवाच लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ। ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनाम्। ओम न कर्मणामनारम्भन् निष्कर्मं पुरुषाश्नुते न च सन्न्यासनादेव सिद्धिं समधि आगच्छति। न हि कश्चित् क्षणमपि जातो तिष्ठत्य कर्मकृत् कार्यते ज्यावसः कर्म सर्वोपकृतिर्जैर्गुणैः। कर्मेन्द्रियाणि संयम्य यः आस्ते मनसा स्मरन् ओम इन्द्रियार्थान् विमूढात्मा मिथ्याचारः स उच्यते। स्तेन्द्रियाणि मनसा नियम्य रवते अर्जुन। ओम कर्मेन्द्रियैः कर्मं युगमं असक्तः स विशिष्यते। नियतं कुरु कर्म त्वं कर्म ज्यायो ज्यकर्मणः शरीरयात्रापि च तेन